आकारान्तः स्त्रीलिङ्गः सीता शब्दः। आकारान्तः स्त्रीलिङ्गः सीता शब्दः। सीता सीता सीते सीते सीताः। सीताः। हे सीते हे सीते हे सीते हे सीते हे सीताः। हे सीताः। सीतां सीतां सीते सीते सीताः। सीताः। सीतया सीतया सीताभ्यां सीताभ्यां सीताभिः सीताभिः सीतायै सीतायै सीताभ्यां सीताभ्यां सीताभ्यः सीताभ्यः सीतायाः सीतायाः सीताभ्यां सीताभ्यां सीताभ्यः सीताभ्यः सीतायाः सीतायाः सीतयोः सीतयोः सीतानां सीतानां सीतायां सीतायां सीतयोः सीतयोः सीतासु सीतासु सीता सीते सीताः। सीता सीते सीताः सीता सीते सीताः। हे सीते हे सीते हे सीताः। हे सीते हे सीते हे सीताः। हे सीते हे सीते हे सीताः। सीतां सीते सीताः। सीतां सीते सीताः सीतां सीते सीताः। सीतया सीताभ्यां सीताभिः सीतया सीताभ्यां सीताभिः सीतया सीताभ्यां सीताभिः सीतायै सीताभ्यां सीताभ्यः सीतायै सीताभ्यां सीताभ्यः सीतायै सीताभ्यां सीताभ्यः सीतायाः सीताभ्यां सीताभ्यः सीतायाः सीताभ्यां सीताभ्यः सीतायाः सीताभ्यां सीताभ्यः सीतायाः सीतयोः सीतानां सीतायाः सीतयोः सीतानां सीतायाः सीतयोः सीतानां सीतायां सीतयोः सीतासु सीतायां सीतयोः सीतासु सीतायां सीतयोः सीतासु सीता सीते सीताः। हे सीते हे सीते हे सीताः। सीता सीते सीताः। हे सीते हे सीते हे सीताः। सीता सीते सीताः। हे सीते हे सीते हे सीताः। सीतां सीते सीताः। सीतया सीताभ्यां सीताभिः सीतां सीते सीताः सीतया सीताभ्यां सीताभिः सीतां सीते सीताः सीतया सीताभ्यां सीताभिः सीतायै सीताभ्यां सीताभ्यः सीतायाः सीताभ्यां सीताभ्यः सीतायै सीताभ्यां सीताभ्यः सीतायाः सीताभ्यां सीताभ्यः सीतायै सीताभ्यां सीताभ्यः सीतायाः सीताभ्यां सीताभ्यः सीतायाः सीतयोः सीतानां सीतायां सीतयोः सीतासु सीतायाः सीतयोः सीतानां सीतायां सीतयोः सीतासु
सीतायाः सीतयोः सीतानां सीतायां सीतयोः सीतासु सीता सीते सीताः हे सीते हे सीते हे सीताः सीतां सीते सीताः सीता सीते सीताः हे सीते हे सीते हे सीताः सीतां सीते सीताः सीता सीते सीताः हे सीते हे सीते हे सीताः सीतां सीते सीताः सीतया सीताभ्यां सीताभिः सीतायै सीताभ्यां सीताभ्यः सीतायाः सीताभ्यां सीताभ्यः सीतया सीताभ्यां सीताभिः सीतायै सीताभ्यां सीताभ्यः सीतायाः सीताभ्यां सीताभ्यः सीतया सीताभ्यां सीताभिः सीतायै सीताभ्यां सीताभ्यः सीतायाः सीताभ्यां सीताभ्यः सीतायाः सीतयोः सीतानां सीतायां सीतयोः सीतासु सीतायाः सीतयोः सीतानां सीतायां सीतयोः सीतासु सीतायाः सीतयोः सीतानां सीतायां सीतयोः सीतासु आकारान्तः स्त्रीलिङ्गः सीता शब्दः सीता सीते सीताः हे सीते हे सीते हे सीताः सीतां सीते सीताः सीतया सीताभ्यां सीताभिः सीतायै सीताभ्यां सीताभ्यः सीतायाः सीताभ्यां सीताभ्यः सीतायाः सीतयोः सीतानां सीतायां सीतयोः सीतासु